प्रिय शिक्षार्थिनः, भारतीय ज्ञान परंपरा इत्यंतर्गते विकसितं संस्कृत व्याकरणम् इति विषयं बहुद्भिः अचिनुत इति कृते अहम् डॉक्टर रामनारायण मीना, सहायक निदेशक शैक्षिक विभाग है, राष्ट्रीय मुक्त विद्यालय शिक्षा संस्थान मुख्यालय है, भवतां स्वागतं करोमि। भारतीय ज्ञान परंपरा इति पाठ्यक्रमस्य अंगभूतोऽयं पाठ्यविषयः अस्य उच्चतर माध्यमिक कक्षायाः कृते निर्धारणम् अस्ति। एतत् पाठ्यक्रमस्य पाठनिचयात्मिकाम् इमाम् अध्ययन सामग्रीं भवते ददत् अहम् परमं हर्षम् अनुभवामि। सरलं संस्कृतं जानन् यः कोऽपि अस्य अध्ययने समर्थो गण्यते। संस्कृतव्याकरणस्य अध्ययनं सोपानक्रमेण भवति, अतः सोपानस्य प्रति पर्व आरोहणं कर्मणैव कर्तव्यम् इति इत्यतः पाणिनीयाम् अष्टाध्यायीं विद्वांसः भिन्नकर्मेणापि व्याख्यातवन्तः। सोऽयं प्रक्रियाक्रमः, तं कर्मम् अवलम्ब्य निर्मिता इयं सामग्री सोपानपर्वकर्मणैव आयोजिता अस्ति। माध्यमिककक्षया एकः भागः, उच्चतरमाध्यमिककक्षया च अवशिष्टभागः वर्तते। एतेन पाणिनीयतन्त्रे प्रवेशाय छात्रस्य योग्यता कल्प्यते। एतत् सामग्री पाणिनीयतन्त्रस्य सश्रद्धम् अध्ययने प्रवेशाय प्ररोचनाय च है। अनया आकरग्रन्था न गतार्था न वाहेया अपि तु गम्भीरतया अध्येया। अस्य अध्ययनेन व्याकरणस्य मूलभूतज्ञानं छात्रस्य भवेत्। सूत्राणि, सूत्रव्याख्या, उदाहरणानि, उदाहरणेषु सूत्रस्य प्रवृत्तिः, रूप निष्पत्तिश्च लक्ष्यलक्षणात्मकोऽयं व्याकरणप्रपञ्च अत्र वर्तते। अध्येता पाठान् सम्यक् पठित्वा पाठगतानां प्रश्नानाम् उत्तराणि स्वयं विचार्य अन्ते प्रदत्तानाम् उत्तराणां दर्शनं कुर्यात्, तै उत्तरै स्वस्य उत्तरं च मेलयेत्। प्रतिपत्रं प्रदत्ते रिक्तभागे स्वस्य टिप्पणीं रचयेत्। पाठान्ते प्रदत्तानाम् उत्तराणि निर्माय परीक्षायै सन्नद्धो भवतुः। अध्ययन आरम्भात् प्राक् नूनमेव अध्येता तत्र दत्तान् बिन्दून् अवलोकयेत्, तेन अध्ययनस्य दिशा गति च सुष्ठु स्याताम्। अध्ययनसंभारे क्वापि काठिन्यम् अनुभूयते चेत् राष्ट्रीयमुक्तविद्यालये शिक्षासंस्थानेन सह ई पत्रद्वारा सम्पर्कं करोतु। जालपुटे अपि सम्पर्कव्यवस्था वर्तते एव। जालपुटकूटः www.nios.ac.in इति अस्ति। पाठ्यविषयोऽयं भवतः ज्ञानं वर्ध्यतात्, परीक्षासु साफल्यम् आह्वेतात्, रुचिं वर्ध्यतात्, मनोरथान् पूरयतात् इति कामयेः। अज्ञानान्धकारस्य नाशाय ज्ञानज्योतिषाय दर्शनाय च इयं मे हार्दिकी प्रार्थना।